मुम्बय्यां पवईमध्ये स्थितः श्री अय्यप्पविष्णुमन्दिरे साप्ताहिकसंस्कृतमेलनं भवति। भारतीयप्रौद्योगिकीसंस्थानस्य उपकेन्द्ररूपेण एव तत्र इदानीं छात्राः संस्कृतं पठन्तः सन्ति। मन्दिरस्य भक्तजनाः एव ते सर्वे। सप्ताहे एकवारं बुधवासरे ते एकवर्षस्य केन्द्रीयसंस्कृतविश्वविद्यालयस्य दीक्षापाठ्यक्रमस्य प्रथमदीक्षापाठनं ते कृतवन्तः एव। किन्तु अहं तत्र गतवान्, तत्र मया ज्ञातम् इति तेषां विभक्तिविषये एव संशयः अस्ति इति। अतः किञ्चित् समयम् अहं तैः सह सम्भाषणं कृत्वा विभक्तिविषयं पाठितवान्। तदनन्तरं मलयाळभाषायाम् एकं पद्यमस्ति, बालप्रबोधनम् इति। बालप्रबोधने संस्कृतव्याकरणविषयानेव तत्र कविना प्रतिपादितं। पुरातनपद्यमेव बालप्रबोधनम्। अतः अहं तैः सह किञ्चित् बालप्रबोधन पाठनं कृतवान्। तदनन्तरं सुधर्मा इति प्रतिदिनसंस्कृतवार्तापत्रमस्ति। मम हस्ते सुधर्मायाः कानिचन प्रतिरूपाणि मम हस्ते आसीत्। अतः सर्वेषां कृते अभ्यासं दत्तवान् अहं। सर्वे एकां वार्तां स्वयमेव पत्रे अन्वेषणं कृत्वा सर्वेषां कृते कक्ष्यायाम् उच्चैः पठनीयम् इति। तत्र रमणी भगिनी आसीत्, गीता भगिनी आसीत्, राजेट्टन् महोदयः आसीत्, प्रिया भगिनी आसीत्, लीला भगिनी आसीत्, तदनन्तरम् इन्दिरा भगिनी आसीत्। इत्युक्ते आहत्य 6 छात्राः एव तत्र आसन्। एकैकं वार्तां स्वीकृत्य ते सुधर्मापत्रपाठनं कृतवन्तः बहु सम्यक् रीत्या। तदनन्तरं केवलम् एकं वाक्यद्वयमेव तावदेव समयः अपि आसीत्। तदनन्तरं वार्तायाः चर्चा अपि अभवत्। लघुचर्चा इत्युक्ते तत्र लकारः कः, विभक्तिः का, पदप्रयोगः कः, यत्र समस्तपदानि आसन् तत्र समस्तपदस्य विग्रहकार्यमपि लघु लघु संस्कृतव्याकरण अंशान् अहं तैः सह चर्चां कृतवान्। आहत्य कक्ष्या 1 होरा आसीत्। सर्वेषां कृते समयः अपि आसीत्। निमिषद्वयं निमिषत्रयम् एकैकं वार्तां चयनं कृत्वा तस्याः वार्तायाः पाठनं, तदनन्तरं चर्चा। बहु सम्यक् रीत्या एव नूतन उपक्रमः एव। मम लक्ष्यं किम् आसीत्? सर्वेषां संस्कृत फङ्क्षनल् ज्ञानं, फङ्क्षनल् नालेड्ज् इति आवश्यकं। केवलम् एकवर्षस्य पाठनं कृत्वा गतवर्षस्य
चतुर्विंशत्यधिकद्विसहस्रतमस्य वर्षस्य फेब्रुवरी मासे प्रायशः फेब्रुवरी मासे एव आसीत् वसन्तपञ्चमी दिने एव तत्र कक्ष्यायाः आरब्धः जातः। तदनन्तरम् इदानीं तु एकवर्षं ते पठितवन्तः, किन्तु विभक्तिविषये तेषां किं वदामि धैर्यं नास्ति। विभक्तिविषये यदि धैर्यं नास्ति चेत् मुखात् सम्भाषणवाक्यानि आगच्छति अपि न। अतः एव ते इदानीमपि सम्भाषणं न कुर्वन्ति। अतः तेषां भयनिवारणं, विभक्तिविषये व्याकरणशाक्तीकरणम् एतत् सर्वम् अहं किञ्चित् प्रयत्नं कृत्वा ह्यः तैः सह कक्ष्यायां चर्चां कृतवान्। अग्रिमे सप्ताहे अपि यदि मम हस्ते समयः अस्ति चेत् बुधवासरे अत्र गत्वा कक्ष्यां स्वीकरिष्यामि इति चिन्तयामि। तेषां संस्कृतज्ञानं यदि संस्कृतसामर्थ्यं, भाषासामर्थ्यम् इति अग्रे वर्धते चेत् सर्वेषां कृते लाभदायकः अपि भवति। ते सर्वे मन्दिरे प्रतिदिनम् आगत्य ललितासहस्रनामार्चना, विष्णुसहस्रनाम नामावली अर्चना, मासे एकवारं या वारद्वयं ते आगत्य नारायणीयपाठनं कुर्वन्ति। वर्षे एकवारं तत्र श्रीमद्भागवतसप्ताहयज्ञं भवति मन्दिरे। तत्रापि ये सर्वे छात्राः सक्रियाः एव। अतः तेषामपि भाषासामर्थ्यं भवति, भगवतः कार्यमपि भवति। पठनार्थं ते मन्दिरं प्रतिसप्ताहम् आगच्छन्ति। प्रतिदिनं देवदर्शनाय ते मन्दिरम् आगच्छन्ति। तदपि केचन भक्ताः तु प्रातःकाले, मध्याह्ने, सायङ्काले द्विवारमपि मन्दिरम् आगच्छन्ति। अतः तत्र आगत्य किञ्चित् समयं ते संस्कृतम् अपि पठन्तः सन्ति इति महदः सन्तोषस्य विषयमेव। सहस्रमुखेषु संस्कृतम् इति अस्माकं भारतीयप्रौद्योगिकी संस्थानस्य लक्ष्यमपि एतदेव। अत्र पवयी मध्ये जनाः, सहस्राधिकाः जनाः संस्कृतेन वदेयुः इति अस्माकं कार्यक्रमस्य रूपरेखा। एतस्य उपक्रमस्य कृते अय्यप्पामन्दिरस्य कार्यकर्तॄणां, भक्तजनानां, तेषां रक्षाधिकारी जनानामपि सहयोगः बहु श्लाघनीयमेव। ते सर्वे अस्माकं संस्कृतेः कृते, संस्कृताय ते समयमपि ददति, पठन्ति च। धन्यवादः।